रसः इति वदामश्चेत् बहुविधार्थाः सन्ति। रसः नाम यदि अलङ्कारशास्त्रे वा साहित्ये पश्यामः रसः नाम नवरसाः शृङ्गार हास्य करुण तदेव रसः इत्युक्ते इतोपि अन्यत्र पश्यामश्चेत् रसः इति कः भवति पररसः भवति नीरसः भवति अस्तु इतोपि तत्र रसः नाम रक्तः रस रक्त मांस मज्ज इति तत्र रसः आगतम् आयुर्वेदे रसः आयुर्वेदे गच्छति सामान्य अतः तत्र रसः रसायनशास्त्रे रसः नाम रसायनं रसायनशास्त्रविषये अस्माकं समीपे शताधिकग्रन्थाः सन्ति एकं ग्रन्थमपि इदानीम् अध्ययनं कर्तुं सिद्धः कोऽपि नास्ति किमर्थं नाम संस्कृतं न जानन्ति सर्वे ग्रन्थाः संस्कृते सन्ति किन्तु कोऽपि अध्ययनं कर्तुं सिद्धः नास्ति शताधिकग्रन्थाः सन्ति अहम् उक्तवान् अहं दृष्टवान् 100 रसायनग्रन्थाः सन्ति तेषां नामानि अपि मम समीपे आसन् किन्तु कोऽपि तस्य अध्ययनं कर्तुं सिद्धः रसायनशास्त्रविषये यदि पश्यामश्चेत् रावणः रावणं सर्वे जानन्ति वा रावणः कुत्र निवसति लङ्कानगरे लङ्कानगरं कीदृशं स्वर्णमय लङ्का स्वर्णमयं किमर्थं स्वर्णमयम् अभवत् किं सर्वत्र स्वर्णं नासीत् वा सर्वत्र स्वर्णं स्वीकृत्य सः नीतवान् वा किमर्थं स्वर्णम् आसीत् सः एतादृशवैज्ञानिकः आसीत् एकलोहेन स्वर्णमपि निर्मातुं शक्नोति स्म तादृशवैज्ञानिकः रावणः इत्युक्ते पश्यन्तु भवन्तः गत्वा एकं लोहं यच्छति चेत् तद् लोहं स्वर्णं करोति सः एतत् साध्यं वा एकं लोकम् अन्यलोहं कर्तुं शक्यते वा अहं कर्तुं शक्यते आधुनिकवैज्ञानिकाः उक्तवन्तः परमाणुसङ्ख्याः भवन्ति प्रत्येकस्य लोहस्य अपि परमाणुसङ्ख्या भवति परमाणुसङ्ख्या इत्युक्ते अर्थः परमाणुसङ्ख्यायामपि इलेक्ट्रान्स् भवति मध्ये अस्माकं कृते किं भवति केन्द्रं भवति केन्द्रं परितः अपि इलेक्ट्रान्स् अटन्ति इलेक्ट्रान्स् 1 2 3 4 एवं भवति इलेक्ट्रान् सङ्ख्यानुगुणमेव परमाणुसङ्ख्या भवति सत्यं वा महोदय प्रोटान्स् न्यूट्रान्स् केन्द्रे भवन्ति इलेक्ट्रान्स् अटन्ति मास् मध्ये प्रोटान् न्यूट्रान् भवति किन्तु इलेक्ट्रान्स् अटन्ति तत्र भवति संख्यानुगुणम् अस्माकं परमाणुसङ्ख्या भवति तर्हि मेर्क्युरी अस्ति मेर्क्युरी संख्या का मेर्क्युरी संख्या का परमाणुसङ्ख्या 80 सत्यं सम्यक् उक्तं 80 अनन्तरं स्वर्णस्य आरम् AU इति वदामः स्वर्णमिति तस्य परमाणुसङ्ख्या का 79 केमिस्ट्रि सर्वे बालाः पठन्ति वा यदि केवलम् एक इलेक्ट्रान् ततः निष्कासयति चेत् मेर्क्युरी स्वर्णं भवति वा न वा भवति न भवति एतद् कार्यं रावणः करोति स्म इति वदन्ति सः रसायनशास्त्रज्ञः रावणः रसायनशास्त्रज्ञः तस्य पाण्डित्यं सामान्यं नास्ति तस्य एक एव दोषः दुर्गुणमस्ति परुषवेदी अपि अस्ति तदपि परुषवेदी अपि एका विद्या अस्ति तदेव तर्हि तत्र तादृशं सः करोति स्म तत्र मेर्क्युरी गोल्ड् यदा कर्तुं शक्यते अन्य तत्र इलेक्ट्रान्स् योजनम् अथवा निष्कासनं कार्यं यदस्ति तद् रावणः जानाति अतः तस्य लङ्का स्वर्णमयम् अवगतं वा सर्वं प्रपञ्चे स्थितं सर्वं सुवर्णं सः किं चोरयित्वा नीतवान् न सः स्वयं निर्मितवान् इति वदन्ति
अनन्तरं तथैव नागार्जुनाचार्यः एकः आसीत्